शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य त्वरदवक्रात्या पारिसत्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं जमाश्रये। व्यासं वसिष्ठनप्तारं सक्ते पौत्रमहल्मसं पराशरात्मजं वन्दे सुगदादं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ओं नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि स सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाप्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणं स्तुवन्दः कमर्चन्दः प्राप्नुयुर्मानवा शुभं। को धर्मः सर्वधर्माणां पवदः परमो मदः किब्जमुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव सार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तवमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। ये समे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्षे नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम्। यानि नामानि गौणानि विज्ञातानि महात्मनः ऋषिभिः परिगीतानि वाणि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः सन्दोनुष्टप्तदा देवो भगवान् देवकीसुतः अमृतां सुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य ध्यान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्सन्तः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां सुद्भवो भानुरिति बीजं देवकी नन्दनस्रष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः सङ्गपृणन्दहि चक्रीति कीलकं साङ्गधन्वा कदाधर इत्यस्त्रं रथाङ्कपाणिरक्षोप्य इति नेत्रं त्रिसामा सामगः सामेति कवसम् आनन्दं परब्रह्मेति योनिः रुदः सुदर्शनकाल इति दिङ्पदः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं शिरोधन्वत्प्रदेशे सुषिमणिविलसत्सैगते मौद्दिकानां मालाक्लुब्धास्नस्तस्फटिकमणिनिभैर्मौद्दिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरुदभ्रैरुबरिविरसितैर्मुक्तपीयूषवर्षैः आनन्दीन पुण्यधरिनलिनगदा सङ्गपाणिर्मुहुन्तः भूपादौ यस्य नाभिर्व्यदसुरनिलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्योर्भुगभविदगनो यस्य वासुदेयमब्धिः अन्दस्तं यस्य विश्वं सुरनरगगो भोहि गन्धर्वदैत्यैः चित्रं रम्यते दं त्रिभुवनवभुषं विष्णुमेशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिगृध्यानगम्यं वन्दे विष्णुं पवभयहरं
सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्कं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूप्रदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्गचक्रं सकिरीटकुण्डलं सबीधवस्त्रं सरसीरिकेक्षणं सगारवक्षस्थलस्थोभिकौस्तुभं नमामि विष्णुं सरसा सदुर्भुजं सायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायदाक्षमलङ्कृतं चन्द्राननं सदुर्भागं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सगितं कृष्णमाश्रये ॐ विश्वस्मै नमः विश्वं विष्णुर्मषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञो सर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवभुः श्रीमान् केशवपुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो मगाश्वनः अनादिनिधनो दादा विदादा दादुरुत्तमः अभ्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविरो ध्रुवः अग्राह्यः शाश्वतकृष्णो लोकिदाक्षप्रदर्दनः प्रबूधस्त्रिगुप्ताम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शकृतज्ञकृतिरात्मवान् सुरेशरणं चर्म विश्वरेदा प्रजाभवः अगस्संवत्सरो व्यालप्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्ध सर्वाधिरच्युतः वृषाभिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्य समात्मा संविदः समः अमोह पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिसुश्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महादभाः सर्वगः सर्वविद्वाणुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्को वेदाङ्को वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृतकृतः सदुरात्मा सदुर्व्यूह सदुर्दंष्ट्रः सदुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनहो विजयो जेदा विश्वयोनिर्पुनर्वशोः उपेन्द्रो वामनप्रांशु रमोघः सुशिरुर्जितः अदीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवभुः श्रीमान् नमे आत्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बदिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुदभा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्तादा सन्धिमांस्त्रः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुदमो धाम सत्य सत्यपराक्रमः निमिषो निमिषश्रग्वी वासस्पतिरुदारधीः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपाद आवद्धनो निवृत्तात्मा समृद्धः संभ्रमर्दनः अगस्संवर्तो वह्निरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्हो नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुसुखी सिद्धार्थसिद्धसङ्कल्पः सिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषभर्वा वृषोदरः वद्दनो वद्दमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुगो नैकरूपो बृहद्रूपः शिबिविष्टप्रकाशनः ओजस्तेजोतिथिधरप्रकाशात्मा प्रदाभणः रुद्धस्पष्टाक्षरो मन्द्रः सन्द्रां सूर्भास्करत्युतिः अमृतां सुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगदस्येतुः सत्यधर्मपराक्रमः
பூதபவ்ய பவன்னாத பவன பாவனோ நலக காமக காமக்ருத்காந்த காம காமப்ரத பிரபு யுகாதிக்ருத்யுகாவர்த்தோ நைகமாயோ மகாசனக அத்ருஷ்யோ வியக்த ரூபஸ்ச சகஸ்ரஜித்தனந்தஜித் இஷ்டோ விசிஷ்ட சிஷ்டேஷ்ட சிகண்டி நகுஷோ விருஷக क्रोधगा क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदिद प्राणदो वासवानुजः अपां निधरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवागणः वासुदेवो बृहद्भानुरादिदेवपुरन्दरः असोगस्तारणस्तारः सूरः शौरिर्जनेश्वरः अनुकूल सदावर्त बत्मी बत्मनिपेक्षणः आत्मनोभोरविन्दाक्ष बत्मगर्भशरीरवृत्त महत्वृत्तो वृत्तात्मा मगाक्षो गरुडध्वजः अदुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिदञ्जयः विक्षरो रोगिदो मार्गो हेदुर्दामोदरः सगः मगीधरो महाभागो वेगवानमिदासनः उद्भवः शोभनो देव श्रीहर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता ककनो गुगः व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परर्ति परमस्पष्टस्तुष्टपुष्टः शुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयोनयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणद प्रणवप्रदुः हरण्यहर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋदुः सुदर्शन काल परमेष्टि परिक्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाघोषो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामगः नक्षत्रनेमिर्नक्षत्री समगः सामः समीगणः यज्ञयुज्यो महेश्यश्च क्रतुः सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमगः सूक्ष्मः सुघोषः सुगतः सुकृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वाबणस्वावसो व्यापी नैहात्मा नैहकर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदक्षरमक्षरम् अविज्ञादा सहस्रांशुर्विदादा कृतलक्षणः कबस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानकम्यपुराधनः शरीरभूतभृद्भोक्ता कबीन्द्रो भूरिदक्षिणः सोमभो मृतभः सोमपुरुजित्पुरुषोत्तमः विनयो जयत्सत्यसन्तो दासार्गसत्वदाम्बदिः जीवो विनयिदा साक्षी मुकुन्दो मितविक्रमः अम्पो निधिरनन्दात्मा महोदधिशयोन्दकः अजो महार्घस्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्तरितसात्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणकनकाङ्गदी गुह्यो कबीरो गहनो गुप्तशक्रगदाधरः वेदास्वाङ्गो जितकृष्णो दृढसङ्घर्षणोच्युतः वरुणो वृषभुष्कराक्षो महामनाः भगवान् भगगानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसप्तमः सुदण्ड्वा कण्डवरसूर्दारुणो द्रविणप्रदः दिवस्पर्क्सर्वदृग्व्यासो वासस्पतिरयो निजः त्रिसामः सामः निर्वाणं पेशजं विसक् सन्न्यासकृच्चमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गस्सान्दिदस्रष्टा कुमुदकुवलेशयः गोगिदो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संसेत्ता सेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीवदि श्रीमदाम्बरः श्रीधः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीहर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षसङ्गसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिसिन्न संशयः उदीर्न सर्वदशक्षुरणीसः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्माणच्चिदकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथप्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिकाकरिः कामदेव कामबाल कामी कान्तकृदाकमः
अनिर्देशवभुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्मवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरयिदा पुण्यपुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना कविः सद्गति सत्कर्ति सत्ता सद्बूधि सत्परायणः सुरसेनो यदुश्रेष्ठः सन्निवासश्रियामुनः बुधावासो वासुदेवः सर्वासु निलयो नलः दर्भः दर्भदो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिः सदाननः एको नैकः स वकाख्यं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमाङ्गो वराङ्गसन्दनाङ्गदी वीरकाविसमशून्यो कृदाशिरसलसलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो दण्ड्यः सत्यमेधाधराधरः तेजो वृषोद्यधिधरः सर्वशस्त्रप्रदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो कदाक्रजः सदुर्मूर्तिः सदुर्बाहुः सदुर्व्यूहः सदुर्गतिः सदुरात्मा सदुर्भावः सदुर्वेदविदेकभात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुबाङ्को लोकसारङ्गः सुदन्तुस्तन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवसुन्दर सुन्दो रत्ननाभसुलोचनः अर्घो वाजस्सन शृङ्गी जयन्तः सर्वविजयी स्वर्णबिन्दुरक्षोप्य सर्ववागीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महानिधिः कुन्दरकुन्दवर्जन्यपावनो निलः अमृतांसो मृदवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुदाबणः न्यग्रोधो दुम्बरो स्वद्धः सानुरान्त्रनिषूदनः सहस्रासि शब्दजिह्वः शब्दैदा शब्दवाहनः अमूर्तिरणगो सिन्त्यो भयकृत् भयनाशनः अनुर्बृहत्कृतस्थूलो गुणो पुनर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंसो वंशवर्धनः पारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणः सामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विगाय सगतिर्ज्योतिः विभुको रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हृदभुक्भोक्ता सुगतो नैकजोक्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनदमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौत्रकुण्डली चक्री विक्रमयूर्जितशासनः शब्दाधिकः शब्दसखः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः समिनाम्बरः वित्वत्तमो वीदवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो स्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो नन्दश्रीर्जितमन्युर्भयाभगः सदुरश्लोकबीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीश्वीरो ऋषिराङ्कतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पः सप्रजाहरः उद्वहः सत्पदाचारः प्राणदः प्रणवप्पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेहात्मा जन्म मृत्युजरादिगः पूर्भुवस्वस्तरुस्तारः सविदा प्रभिदामगः यज्ञो यज्ञवधरज्वा यज्ञाङ्गो यज्ञवागणः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञकुह्यमन्नमन्नात एव च आत्मयोनिस्वयं जादो वैगानः सामहायनः देवकीनन्दनः स्रष्टा सिद्धिसप्पाबनासनः सङ्गप्रनन्दकी चक्री सार्ङ्गधन्वा कदाधरः रदाङ्कपाणिरक्षोप्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गति सार्ङ्गी सङ्गे चक्रे सनन्तके श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतो वनमाली गति सार्ङ्गी सङ्गी चक्रे सनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतो वनमाली गति सार्ङ्गी सङ्गी चक्री सनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतो श्रीवासुदेवो विरक्षतो ॐ नम इति
इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयान् नित्यं यश्चाभिपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तः ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वश्योदयनसंवृत्तः स्यात् सूत्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मस्मर्थार्थी सार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी साप्नुयात् प्रजां भक्तिमान् यस्तोत्थाय सुतत्कथमानसः सहस्रं वासुदेवस्य नाम्नां मेधप्रकीर्तयेत् यस प्राप्नोति विपुलं ज्ञाति प्रधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमं नपयं क्वसिताप्नोति वीर्यं देशश्च विन्दति भवत्यरोहात् विधिमान् बलरूपगुणान्विदः रोहाद्दो मुच्यते रोहात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत बीदस्तु मुच्येदाबन्नाबदः दुर्गान् यदितरत्याशु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविसुत्तात्मा यादि ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्मं मृत्युजराव्याधि भयं नैवोपजायते इमं स्तव मदीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्तिश्रुत्रदिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं ललोभा नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्च चन्द्रार्कनक्षत्रा कम्तिशो भूर्महो दधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगत्वसे वर्धतेदं कृष्णस्य शशराक्षरम् इन्द्रियाणि मनोबुद्धसत्त्वं तेजोबलं त्रिदिः वासुदेवात्मकान्याकुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्चिदः ऋषयपितरो देवा महाभूतानि दादवः जङ्गमाजङ्गमं सेदं जगन्नारायणोद्भवं योगाज्ञानं सदा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा पुङ्क्ते विश्वभुक्कव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत्यैच्छेत् पुरुषश्रेय प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मभद्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्रादापवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासिदं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे ॐ नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वगाम्यहम् परित्राणाय साधूनां विनाशाय सदुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शिथिलाक्षबीधा कोरेषु व्याधिषु वर्धमानाः
सङ्गीत्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। आर्ता विषण्णा शिथिलाक्षबीधा कोरेषु व्याधिषु वर्धमानाः सङ्गीत्य नारायणशब्दमात्रं मुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं संयदां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि सातिरिक्तानि समस्व पुरुषोत्तम। सर्वं श्रीकृष्णार्पणमस्तु। ॐ नमो नारायणाय।